ఈ పాఠశాలార్థం సమాగతేభ్యः సర్వేభ్యः अपि स्वागतम्। अहं राजीव गांधी परिसरे राष्ट्रीय संस्कृत संस्थाने आचार्यः अस्मि। मम नाम नरसिंहमूर्तिः इति। सम्प्रति परिभाषेन्दुशेखरे असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषामाश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। परिभाषायाम् अंगशब्देन किं गृह्यते, वलिलोपे अंतरंगपरिभाषा प्रवर्तते न वा, संज्ञाकृत बहिरंगत्व अनाश्रयणे किं प्रमाणम्, अंतरंगे कर्तव्ये जातं तत्काल प्राप्तिकञ्च बहिरंगम् असिद्धं भवति इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। गते पाठे असिद्धं बहिरंगमन्तरंगे इति परिभाषायाः आरंभे अर्थकृतं बहिरंगत्वं शास्त्रे न स्वीक्रियते इति नतिस्रचतस्री इति सूत्रेण ज्ञापितमस्ति। तदनन्तरं तत्रैव अंतरंगं नाम किं, बहिरंगं नाम किम् इति अंतरंग बहिरंग पदार्थयोः विचारः कृतः। तदनन्तरं स्योनः इति रूपविषये तत्र ऊनशब्दमाश्रित्य यणादेशः न शब्दमाश्रित्य गुणः इति भाष्ये भाष्यकारेण उक्तं, तत्र कैयटोक्तं व्याख्यानम् अयुक्तम् इति सप्रमाणं निरूपितम्। इदानीम् अत्र परिभाषायाम् अंगशब्देन किं गृह्यते इति विचार्यते। तत्र स्योनः इत्यत्र शिवु न इत्यवस्थायां तत्र लघूपदगुणः प्राप्नोति पुगन्तलघूपदस्य इति सूत्रेण। छोश्चूडनुनासिके च इत्यनेन ऊट् च प्राप्नोति। इदानीं गुणे कृतेपि सेव् न इत्यवस्थायाम् ऊट् भवति, गुणे अकृतेपि सिव् न इत्यवस्थायामपि ऊट् प्राप्नोति। अतः कृताकृतप्रसङ्गित्वात् ऊट् शास्त्रं नित्यशास्त्रं भवति। अतः नित्यत्वात् तत्र ऊट् भवति इति शङ्का कृता। तदानीं यथा ऊट् गुणे कृते अकृतेपि प्राप्नोति, तद्वत् ऊट् कृते अकृतेपि गुणः प्राप्नोति। ऊठि सति सि ऊ न इत्यवस्थायां गुणः प्राप्नोति, ऊट् अकृते सिव् न इत्यवस्थायामपि गुणः प्राप्नोति। अतः यथा लघुपदगुणः गुणस्य ऊट् शास्त्रस्य उभयोः शास्त्रयोः इदानीं नित्यत्वमस्ति। अतः किं कार्यम् अत्र कर्तव्यम् इति शङ्का उत्पन्ना। तदानीं कृताकृतप्रसङ्गित्वम् इति यल्लक्षणमस्ति तस्मिन् लक्षणे बाधकाबाधित इति विशेषणं दीयते। बाधकाबाधित कृताकृतप्रसङ्गि कार्यं यद्भवति तन्नित्यं भवति इति निर्णयः स्वीक्रियते। इदानीं गुणे ऊठाबाधितत्वात् ऊठाबाधितत्वात् गुणशास्त्रम् अनित्यं भवति। अतः नित्यत्वात् तत्र गुणः प्रवर्तते। अतः इदानीं गुणे सति सि सेवु न इति प्राप्नोति। अतः यदि संज्ञाकृत बहिरंगत्वं भाष्यकार अभिमतं चेत् तदानीं गुणस्य बह्व्यः संज्ञाः अपेक्षिताः। ऊठस्तु तावतीनां संज्ञानाम् अपेक्षा नास्ति। अतः अंतरंगत्वात् अत्र ऊठि एव स्यात् इति भाष्यकारः वदेत्। परन्तु भाष्यकारः एवम् उक्तवान्, ऊन शब्दमाश्रित्य यणादेशः न शब्दमाश्रित्य गुणः इत्येव उक्तवान्। अनन्तरं गत्वा परत्वाद् गुणः इति व्याख्यानं तस्य कृतवान् कैयटः। अतः कैयटोक्तव्याख्यानम् अयुक्तम्। ऊनशब्दमाश्रित्य यणादेशः न शब्दमाश्रित्य गुणः इति कथयितुः भाष्यकारस्य आशयः कः इति चेत् सप्तम्याद्यन्ततया यत्र निमित्तम् उपात्तं भवति तादृशेषु स्थलेष्वेव
असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा प्रवर्तते इति तेषाम् अयमाशयः अत्र परिभाषायाम् अङ्गशब्देन निमित्तमेव ग्राह्यम् अतः अर्थकृतं वा बहिरङ्गत्वं संज्ञाकृतं वा बहिरङ्गत्वं शास्त्रकृत्सम्मतं नास्ति इति भाष्यकाराणाम् आशयः। अर्थनिमित्तिकस्य बहिरङ्गत्व अस्वीकारादेव गौधेरः पचेत् इत्यादि रूपाणां सिद्धिः। तथा हि गौधेरः इत्यत्र गोधायाः अपत्यम् इत्यर्थे षष्ट्यन्तात् गोधाशब्दात् गोधायाः ढक् इति सूत्रेण ढक् प्रत्ययः। ढक् प्रत्यये ककारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति। अतः अयं प्रत्ययः कित् भवति। कित्वात् तथितत्वाच्च किति च इत्यनेन आदिवृद्धिः भवति। गोध इति गौध इति भवति। अतः गौध ढक् इति स्थिते इदानीं ढकारस्य आयने ईनि ययः फठ गछ खां प्रत्ययादीनाम् इति सूत्रेण ढकारस्य एयादेशः। एयादेशे गौध एय् र इति स्थिते इदानीं यस्येति च इत्यनेन तद्धिते परे भस्य इवर्णावर्णयोर्लोपः स्यात् इति आकारस्य लोपे सति गौधु एयु र मेलने गौधेयु र। इदानीं रेफरूप वल्परकत्वेन यकारस्य लोपोव्योर्वलि इत्यनेन लोपे गौधेरः इति रूपं भवति। यदि अर्थनिमित्तकस्यापि बहिरङ्गत्वं स्वीक्रियेत तदानीं गौध इय् र इत्यवस्थायां यथा लोप अनन्तरं यस्येति लोप अनन्तरं गौधेयु र इति जातम्। इदानीं वलिलोपे कर्तव्ये वलिलोपस्य निमित्तं केवलं वल्परकत्वमेव। अत्र एयादेशः आयने ईनि ययः पठगजकां प्रत्ययादीनाम् इति सूत्रेण कृतः। तत्र प्रत्ययादित्वं प्रत्ययत्वम् इत्यादि सर्वं अपेक्षितम्। अतः अन्तरङ्गे केवलवल्निमित्तके यकारलोपे कर्तव्ये अन्तरङ्गे लोपे कर्तव्ये बहिरङ्गस्य संज्ञाकृतबहिरङ्गत्वस्वीकारे अथवा अर्थनिमित्तबहिरङ्गत्वस्वीकारे इदानीम् एयादेशस्य असिद्धत्वे तत्र यकारस्यैव अभावेन लोप एव न स्यात्। तथा चेत् गौधेरः इति रूपं न सिद्ध्येत्। गौधेरः इति रूपं कदा भवति संज्ञाकृतबहिरङ्गत्वस्य अस्वीकारादेव। अतः अत्र असिद्धत्व अभावात् येलोपे गौधेरः इति रूपं सिद्ध्यति। एवमेव पचेत् इत्यत्र पचधातोः कर्तरि विधिलिङ्लकारे प्रथमपुरुष एकवचने तिप्रत्यये कर्तरि सेप् इत्यनेन सेपि पचत् इति स्थिते यासुट्परस्मैपदेषु उदात्तोङ् इत्यनेन यासुडागमे पच यास् त् सुट्तिथोः इत्यनेन सुडागमे उभयोः सकारयोः लिङ्गस्सलोपो अनन्त्यस्य इत्यनेन लोपे सति पच या त् इति स्थिते इदानीं या इत्यस्य अतोययः इति सूत्रेण अतः परस्य सार्वधातुकावयवस्य या इत्यस्य ई स्यात् इत्यनेन या इत्यस्य इयादेशे पच ईय् तु इति स्थिते आद्गुणः इत्यनेन गुणे सति पचेयु तु। इदानीं यकारस्य लोपोव्योर्वलि इत्यनेन लोपे पचेत् इति रूपं भवति। अत्रापि इदानीं पचेत् पचेयु तु इत्यवस्थायां यदा लोपोव्योर्वलि इत्यनेन लोपः क्रियते तदानीं इयादेशस्य असिद्धत्वे असिद्धं यदि अर्थकृतबहिरङ्गत्वं स्वीक्रियते चेत् तदानीम् इयादेशस्य बहिरङ्गत्वात् असिद्धत्वे तत्रापि यकाराभावेन लोपोव्योर्वलि इति लोपः न स्यात्। अतः ये गौधेरः पचेत् इत्यादि रूपाणि वयं परिशीलयामश्चेत् अर्थकृतबहिरङ्गत्वं नास्ति इति बोध्यते। केचन एवं वदन्ति अत्र अर्थनिमित्तस्यापि बहिरङ्गत्वं स्वीक्रियते भोः, परन्तु वलिलोपे अन्तरङ्गपरिभाषा न प्रवर्तते।
बलिलोपे अन्तरङ्गपरिभाषा न प्रवर्तते इति स्वीकारात् अत्र इदानीं बहिरङ्गस्यापि एयादेशस्य वा बहिरङ्गस्य इयादेशस्य वा तत्र असिद्धत्वं न भवति। अतः यकारलोपः उभयत्रापि भवति। अतः अत्र तावता गौधेरः पचेत् इति रूपसाधनार्थम् अर्थनिमित्तकबहिरङ्गत्वं शास्त्रे न स्वीक्रियते इति कल्पना कर्तुं न शक्यते इति केचन वदन्ति। तत्तु न युक्तं। वलिलोपे विषयेपि अन्तरङ्गपरिभाषायाः सञ्चारः भाष्यादिषु कृतः। यथा तत्र भाष्ये एवं विचारः कृतः, व्रश्च धातुः ओ व्रश्चु छेदने इत्यत्र विद्यमान व्रश्च धातुः विद्यमानः यः वकारः अस्ति तस्य वकारस्य लोपो व्योर्वलि इत्यनेन लोपः कुतो न भवति इति आशंका कृता। तदनन्तरं तत्र वस्तुतः लक्ष्ये एवं प्रदर्शितं, व्रश्चनः इत्यत्र व्रश्च धातोः नन्द्यादित्वात् ल्युप्रत्ययः कृतः। नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इत्यनेन ल्युप्रत्यये ल्यु इत्यस्य युवोरणाकौ इत्यनेन अनादेशे सति व्रश्चु अन इति स्थिते इदानीम् अत्र वकारोत्तरवर्ती वकारस्य लोपोव्योर्वलि इत्यनेन लोपः प्राप्नोति इति आशंक्य, यदि सर्वत्र वकारस्य लोपः भवति चेत् यतोहि प्रत्ययं निमित्तीकृत्य न केवलं धातुः विद्यमानरेफं निमित्तीकृत्य एव तत्र वकारस्य लोपः प्राप्नोति। अतः सर्वत्र एवं रीत्या लोपः भवति चेत् तर्हि किमर्थं तत्र वकारोच्चारणम्? अतः वकारोच्चारणसामर्थ्यात् उपदेशसामर्थ्यात् तत्र वकारस्य लोपः न भवति इति समाहितं। तदुपरि यदि सर्वत्र भवदुक्तरीत्या वकारानन्तरं रेफ एव भवति चेत् लोपो व्योर्वलि इत्यनेन लोपस्य प्रसक्तिः स्यात्। परन्तु सर्वत्र एवं नास्ति। यथा वृश्च धातोः लट्लकारे अयञ्च धातुः तुदादिगणे अस्ति। तुदादित्वात् शप्रत्ययः भवति। शप्रत्ययः अपित्सार्वधातुकं भवति। अतः अपित्सार्वधातुकं ङिद्वद् भवति। ङित्वात् तत्र सम्प्रसारणं भवति। ग्रहिज्या वयव्यधिवष्टि विचति पृच्छति भृज्यतीनां किति च इत्यनेन सम्प्रसारणं रेफस्य ऋकारः आगच्छति। तदानीं व्रश्च इति वृश्च इति भवति। इदानीम् अत्र वकारस्य वल्परकत्वं नास्ति। वल्परकत्वाभावात् अत्र लोप एव न भवति। अतः अत्र वकारोच्चारणस्य चारितार्थ्यमस्ति खलु। अतः वकारोच्चारणसामर्थ्यात् तत्र लोपः न भवति इति वक्तुं न शक्यते इति चेत् तत्रापि समाधानमुच्यते। तत्रापि सम्प्रसारणम् इदानीं लोपे कर्तव्ये सम्प्रसारणम् असिद्धं भवत्येव। कारणं लोपस्य निमित्तमस्ति केवलं रेफः, सम्प्रसारणस्य निमित्तमस्ति बहिर्भूत शप्रत्ययः। अतः अन्तरङ्गे लोपे कर्तव्ये बहिरङ्गस्य सम्प्रसारणस्य असिद्धत्वात् तत्रापि रेफ एव तत्र अस्ति। अतः तत्रापि लोपः सर्वत्र वल्परकत्वम् अस्त्येव। अतः अन्ततः उपदेशसामर्थ्यादेव तत्र न भवति इति भाष्यकारेण समाहितं। यदि वलिलोपे अन्तरङ्गपरिभाषा न प्रवर्तेत तर्हि उपदेशसामर्थ्यात् तत्र लोपो भवति इति भाष्यकाराणां तावत्पर्यन्तानुधावनं व्यर्थं स्यात्। अतः वलिलोपे अन्तरङ्गपरिभाषा प्रवर्तत एव। अर्थनिमित्तकस्य बहिरङ्गत्वं नास्ति इति कारणादेव गौधेरः पचेदित्यादिस्थलेषु यकारलोपः भवति इति वक्तव्यम्। इतः परं कश्चित् विचारः। इदानीं पञ्चन् शब्दः अस्ति। पञ्चन् शब्दः नित्यं बहुवचनान्तः। तस्य स्त्रीलिङ्गे इदानीं पञ्चन् जस् इति स्थिते इदानीम् अत्र जस् प्रत्ययः कृतः, तस्य षड्भ्यो लुकि इत्यनेन लुक् कृतं। लुग् अनन्तरम् इदानीं सुप्तिङन्तं पदम् इत्यनेन पदसंज्ञायां नकारस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन लोपे सति पञ्च इति जातम्। इदानीं पञ्च इत्यदन्तः अस्ति।
अदन्तत्वात् अजाद्यतस्टाप् इत्यनेन टाप् अत्र प्राप्नोति। प्राप्ते तस्य न षट्स्वस्रादिभ्यः इत्यनेन निषेधात् अत्र टाप् न भवति, पञ्च इत्येव रूपं भवति इति। अत्र इदानीं शङ्का, पञ्चन् इत्यत्र टाप् अन्तरङ्गं कार्यमस्ति। अन्तरङ्गे टापि कर्तव्ये संज्ञां पदसंज्ञां प्रातिपदिकसंज्ञां निमित्तीकृत्य तत्र नलोपः कृतः। अतः नलोपस्य तत्र नलोपकार्यं बहिरङ्गं भवति। अन्तरङ्गे टापि कर्तव्ये बहिरङ्गस्य नलोपस्य असिद्धत्वात् तत्र इदानीं नकारस्य स्थितिः भवति। नलोपः असिद्धः इति चेत् पुनः नकारः तत्र तिष्ठति। नकारः भवति चेत् तत्र टापः प्राप्तेरेव अभावेन तत्र नलोपः प्रातिपदिकान्तस्य तत्र न षट्स्वस्रादिभ्यः इति निषेधस्य को वा अवसरः इति चेत् तत्र वस्तुतः इदानीं अन्यापि एका शङ्का अस्ति। पञ्चन् शब्दः यदा नकारान्तः भवति तदानीं तस्य स्नान्ता षट्, षकारान्ता नकारान्ता च संख्या षट् संज्ञा स्यात् इत्यनेन षट् संज्ञा भवति। इदानीं नकारान्तत्वमेव नास्ति, अकारान्तत्वमस्ति। अकारान्ते पञ्च इति पञ्चन् शब्दे अकारान्त पञ्चन् शब्दे इदानीं अकारान्त इत्यस्य आशयः कः इति चेत् पूर्वं नकारान्तः इदानीं तु अकारान्तः। अतः अत्र षट्संज्ञा वस्तुतः कथम् इति चेत् अत्र भूतपूर्व षट्संज्ञामादाय अस्य षट्स्वस्रादिभ्यः इत्यनेन निषेधः वक्तव्यः इत्युक्तं। तत्र षट्संज्ञायां कर्तव्यायां नलोपस्य बहिरङ्गासिद्धत्वेन न षट्स्वस्रादिभ्यः इति निषेधः कथम् इति। अतः अनेन ज्ञायते षट्संज्ञायां कर्तव्यायां नलोपस्य असिद्धत्वम् इति कथनेन अत्र संज्ञाकृतबहिरङ्गत्वं स्वीकृतम् इति। परन्तु तत्तु न युक्तं। भाष्यकारवचनं किमपि अस्माकं प्रमाणमस्ति वा इति परिशीलयामश्चेत् ये ऊनशब्दमाश्रित्य यणादेशः न शब्दमाश्रित्य गुणः इति भाष्यकारवचनात् अत्र संज्ञाकृतबहिरङ्गत्वं वा अर्थकृतबहिरङ्गत्वं वा शास्त्रसम्मतं नास्ति। संज्ञाकृतबहिरङ्गत्वम् इदानीं नास्ति इति भवान् वदति। संज्ञाकृतबहिरङ्गत्वं नास्ति इत्यत्र सूत्रकारस्य सूत्रं किमपि अस्ति वा इति वयं परिशीलयामश्चेत् सूत्रकारस्य सूत्रमपि अस्माकम् उपलभ्यते। सूत्रकारेण नलोपः सुप्स्वरसंज्ञातुग्विधिषु कृति इति सूत्रेण सुविधौ स्वरविधौ संज्ञाविधौ कृतितुग्विधौ च नलोपः असिद्धः भवति नान्यत्र इति सूत्रस्य अर्थः। यथा इदानीं वृत्रं हन्ति इत्यर्थे वृत्रोपपदात् हनधातोः क्विप्रत्ययः। क्विप्रत्ययः अस्ति वृत्रहन् क्विप्। क्विप् सर्वलोपि प्रत्ययः, सर्वात्मना तस्य लोप एव भवति। इदानीं कृदन्तत्वेन प्रातिपदिकसंज्ञायां ततः भ्यां प्रत्यये सति वृत्रहन् भ्याम् इति स्थिते इदानीं भ्यां प्रत्यये परे स्वादिश्वसर्वनामस्थाने इत्यनेन वृत्रहन् इत्यस्य पदसंज्ञा अस्ति। पदसंज्ञायाः सत्वात् अत्र वृत्रहन् इत्यत्र विद्यमानस्य नकारस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपे सति वृत्रः भ्याम् इति भवति। वृत्रः भ्याम् इति रूपं भवति। अत्र यदा नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः कृतः तदानीं वृत्रः भ्याम् इति स्थिते वस्तुतः वृत्रः इति क्विबन्तमस्ति। तत्र क्विप्रत्ययः कृतः, क्विप्रत्ययस्य लोपः कृतः। प्रत्ययलक्षणेन क्विपम् आनयामश्चेत् इदानीं वृत्रः इति ह्रस्वान्तमस्ति, तस्य पिति कृति परे ह्रस्वस्य पिति कृति तुकु इत्यनेन तुगागमः ह्रस्वान्तस्य ह्रस्वस्य तुगागमः प्राप्नोति इति आशङ्क्य तत्र नलोपः सुप्स्वरसंज्ञातुग्विधिषु कृति इति सूत्रेण कृतितुग्विधौ नलोपः असिद्धः भवति। असिद्धत्वात् अत्र तुगागमः न भवति
इति बोधयितुं सूत्रम् आरब्धम्। यदि संज्ञाकृतं बहिरङ्गत्वं सूत्रकारसम्मतं चेत् तदानीं कृतितुग्रहणस्य आवश्यकता नास्ति। यदा वृत्रःभ्याम् इत्यवस्थायां तुक् कर्तुं तुकः निमित्तं किमस्ति इति चेत् ह्रस्व एव, पितिकृतिपरे ह्रस्व एव। नलोपस्य निमित्तं किमस्ति? पदसंज्ञा प्रातिपदिकसंज्ञा च उभे संज्ञे तत्र निमित्ते। अतः अन्तरङ्गे ह्रस्वस्य पितिकृतिकीचरेण तुगागमे कर्तव्ये बहिरङ्गस्य नलोपस्य असिद्धत्वात् तत्र परिभाषा एव तत्र तुकः वारणसम्भवे तत्र तुग्वारणार्थं कृतं सूत्रे तुग्वारणार्थं कृतं कृतितुग्रहणं व्यर्थं। तद्व्यर्थीभूय अत्र संज्ञाकृतं बहिरङ्गत्वं नास्ति इति ज्ञापयति। संज्ञाकृतबहिरङ्गत्वस्य अभावात् इदानीं नलोपस्य असिद्धत्वं तत्र वक्तुं न शक्यते। तथा चेत् इदानीं ह्रस्वान्तः अस्ति अतः ह्रस्वात् परत्वेन ह्रस्वम् अस्ति इति मत्वा अत्र ह्रस्वस्य पितिकृतितुकीचरेण तुगागमे प्राप्ते तुगागमवारणार्थं कृतितुग्रहणं स्वांसे चरितार्थम्। अत्र नलोपस्य भ्यां पदसंज्ञानिमित्तकत्वेन पदसंज्ञायां निमित्तं भ्याम् अस्ति। अतः भ्यां निमित्तकत्वेन परनिमित्तकत्वात् अत्र अस्य परनिमित्तकत्वात् अत्र बहिरङ्गत्वं वक्तुं शक्यते खलु भ्यामः इति चेत् तत्र उच्यते पदसंज्ञायां भ्यामः निमित्तकत्वेपि नलोपस्य तन्निमित्तकत्वाभावात् परम्परया निमित्तत्वम् आदाय बहिरङ्गत्वादिकं वक्तुं न शक्यते इति ग्रन्थकर्तुः आशयः अस्ति। इदानीं पूर्वमेव उक्तम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः आरम्भे एव उक्तम् एकं शास्त्रं स्वीकृत्य इदं शास्त्रम् अन्तरङ्गम् इदं शास्त्रं बहिरङ्गम् इति वा वक्तुं न शक्यते। द्वयोः शास्त्रयोः यथा द्वयोः शास्त्रयोः स्थितिः यदा भवति प्राप्तिः यदा भवति तदानीम् अस्य शास्त्रापेक्षया इदं शास्त्रम् अन्तरङ्गम् एतत् शास्त्रापेक्षया एतत् शास्त्रं बहिरङ्गम् इत्येवं रीत्या द्वयोः सूत्रयोः मध्ये एव अन्तरङ्गबहिरङ्गविचारः कर्तव्यः इति पूर्वमेव उक्तम्। इदानीं क्वचित् किं भवति द्वयोः कार्ययोः युगपत् प्राप्तिः भवति। यथा वृश्चति इत्यत्र परिशीलयामश्चेत् तत्रैव सम्प्रसारणं तत्रैव लोपोयोर्वलि इत्यनेन लोपः प्राप्नोति तदानीमेव सम्प्रसारणमपि प्राप्नोति। तदानीम् अन्तरङ्गे लोपोयोर्वलि इत्यनेन लोपे कर्तव्ये बहिरङ्गस्य सम्प्रसारणस्य असिद्धत्वम् इति। क्वचित् किं भवति बहिरङ्गं कार्यं जातं भवति तदानीम् अन्तरङ्गे कर्तव्ये बहिरङ्गस्य असिद्धत्वम्। अत एव परिभाषायाः अर्थनिर्णयवेलायां पूर्वमुपयुक्तम् अन्तरङ्गे कर्तव्ये बहिरङ्गस्य असिद्धत्वम्। जाते बहिरङ्गे अन्तरङ्गे कर्तव्ये बहिरङ्गस्य असिद्धत्वम्। अन्तरङ्गं कार्यं जातं तदानीं बहिरङ्गं कार्यं जातं तदानीम् अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गस्य असिद्धत्वं। क्वचित् अन्तरङ्गं कार्यं प्राप्नोति बहिरङ्गं कार्यं प्राप्नोति तदानीम् अन्तरङ्गकार्यदृष्ट्या बहिरङ्गकार्यस्य असिद्धत्वम् इति। इदानीं जातस्य बहिरङ्गस्य उदाहरणं वयं परिशीलयामश्चेत् पचावेदम् इति भवति। अत्र पचावा इदं पचावा इति पच धातोः कर्तरि लोट् उत्तमपुरुष द्विवचने पचावा इति रूपं भवति। पचावा तदनन्तरम् इदम् इदानीम् आद्गुणः इत्यनेन गुणे सति पचावेदम् इति जातम्। अत्र एकादेशः कृतः खलु एकादेशस्य पूर्वान्तवद्भावे सति इदानीं पचावे इति लोडुत्तमं भवति। अतः लोडुत्तमम् इदानीम् उत्तमः इदानीम् एकारान्तः अस्ति। एकारान्तस्य सत्वात् एत ऐ इत्यनेन लोडुत्तमस्य एत ऐ स्यात् इत्यनेन ऐकारः कुतो न यथा एधै इत्यादिस्थलेषु कृतं तद्वत् अत्र ऐकारः कुतो न
इति आशङ्क्य तत्र इदानीम् एवमुक्तं पचावे इत्यत्र गुणः कृतः खलु गुणः बहिरङ्गः भवति कथं गुणस्य बहिरङ्गत्वम् इति चेत् पदद्वयसम्बन्धे वर्णद्वयापेक्षत्वेन बहिरङ्गः भवति एत ऐ इति ऐकारस्य तु किमपि निमित्तं नास्त्येव लोडुत्तमस्य एत ऐ स्यात् अपरनिमित्तकत्वेन एकारः एत इति इत्यनेन विधीयमानं कार्यम् अन्तरङ्गं भवति अतः अन्तरङ्गे एत ऐ इत्यनेन ऐत्वे कर्तव्ये बहिरङ्गस्य गुणस्य असिद्धत्वात् तत्र यदा एत ऐ इति कर्तुं वयम् उद्युक्ताः भवामः तदानीं तत्र एकार एव नास्ति एकारस्य अभावात् एत ऐ इत्यनेन ऐकारः तत्र न भवति अतः पचावेदम् इति रूपं सिद्ध्यति इति एवञ्च जातस्य बहिरङ्गस्य उदाहरणं भवति पचावेदम् इति एवञ्च जाते बहिरङ्गे अन्तरङ्गे कर्तव्ये बहिरङ्गमसिद्धं भवति समकालप्राप्तयोः अन्तरङ्गबहिरङ्गयोः उभयोः समकालप्राप्तयोः विषयेपि अन्तरङ्गे कर्तव्ये बहिरङ्गं शास्त्रम् असिद्धं भवति इति असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अर्थः लब्धः अत्र केचन किं वदन्ति केवलं जातबहिरङ्गासिद्धत्वविषये एव असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा प्रवर्तते समकालप्राप्तबहिरङ्गासिद्धत्वविषये तु इयं परिभाषा न प्रवर्तते तत्र पृथक् अन्तरङ्गं बहिरङ्गात् बलीयः इति पृथक् परिभाषा अस्ति सा परिभाषा समकालप्राप्तबहिरङ्गासिद्धत्वविषये प्रवर्तते इति वदन्ति परन्तु तत्तु न युक्तं भाष्ये अन्तरङ्गं बहिरङ्गात् बलीयः इति परिभाषा प्रत्याख्याता इमां परिभाषाम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषां स्वीकृत्य तां परिभाषां प्रत्याख्यातवान् भाष्यकारः अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः एव इदानीम् अर्थद्वयं भवति प्रत्येकं परिभाषायाः एकं लिङ्गं भवति लिङ्गं नाम एकं चिह्नम् एतादृशं भवति चेत् परिभाषा प्रवर्तते इति प्रकृतपरिभाषायाः लिङ्गं किम् इति वयं किञ्चित् परिशीलयामश्चेत् अस्याः परिभाषायाः लिङ्गमस्ति अन्तरङ्गशास्त्रत्वं यत्र अन्तरङ्गशास्त्रत्वं तत्र इयं परिभाषा प्रवर्तते इति निश्चीयते अस्याः परिभाषायाः ज्ञापकमस्ति वाहवूट् सूत्रस्थम् ऊड्ग्रहणं ज्ञापकं वाहवूट् इति सूत्रं षष्ठाध्याये चतुर्थपादे त्रयोदशं सूत्रमस्ति वाहवूट् इति सूत्रेण भस्यवाहः सम्प्रसारणम् ऊट् स्यात् इति ऊट् कार्यम् अनेन विधीयते अस्य सूत्रस्य किम् उदाहरणम् इति वयं किञ्चित् परिशीलयामश्चेत् विश्वौहः इति रूपसिद्धिः अस्य सूत्रस्य प्रयोजनं विश्वौहः इत्यत्र विश्वोपपदात् वहधातोः ण्विप्रत्ययः ण्विप्रत्यये सति ण्विप्रत्ययः सर्वलोपि प्रत्ययः नित्वात् अस्य अत उपधायाः इत्यनेन उपधावृद्धिः भवति तदानीं विश्ववाह् इति जाते इदानीं ण्विप्रत्ययः कृत्प्रत्ययः कृतन्तत्वेन कृतन्तस्समासाश्च इत्यनेन प्रातिपदिकसंज्ञायां तस्मात् द्वितीया बहुवचने शस् प्रत्यये विश्ववाह् शस् शस् इत्यत्र शकारस्य लसक्वद्धितेः संज्ञा भवति विश्ववाह् अस् इति स्थिते इदानीम् अनेन सूत्रे शस् प्रत्यये परे अजादिप्रत्ययपरकत्वात् यचिभम् इत्यनेन भसंज्ञा भवति भसंज्ञाया सत्वात् ये वाहवूट् इति सूत्रेण भस्य वाहः सम्प्रसारणम् ऊट् स्यात् इत्यनेन भसंज्ञकस्य वाह् इत्यस्य सम्प्रसारणं भवति तच्च सम्प्रसारणम् ऊट् भवति इति ऊट् भवति तदानीं विश्व उ आह् अस् इति भवति इदानीम् उ आह् इत्यत्र सम्प्रसारणाच्च इत्यनेन पूर्वरूपे सति विश्व ऊह् अस् इदानीम् एत्येतत्यूट्स् इति सूत्रेण वृद्धौ सति अकार ऊकारयोः वृद्धौ विश्वौः अस् इदानीं मेलने विश्वौहस् ऋत्वे विसर्गे विश्वौहः इति रूपं भवति अत्र इदानीम् ऊड् ग्रहणं कृतं
ऊड्ग्रहणं किमर्थं कृतम् एत्येतत् यूट्स् इति सूत्रेण अत्र वृद्धिः भवतु विश्वौहः इति रूपं भवतु इत्याशयेन इदानीम् ऊड्ग्रहणं मास्तु वाहः इत्येव सूत्र्यतां वाहः इत्येव सूत्रं भवतु तदानीं वसोः सम्प्रसारणम् इति सूत्रात् सम्प्रसारणम् इत्यन वर्तते एवञ्च भस्य वाहः सम्प्रसारणं भवति इति सूत्रार्थः भवति तथा चेत् इदानीं विश्ववाह इत्यवस्थायाम् इदानीं वकारस्य सम्प्रसारणे अस्ति विश्व उ आह सम्प्रसारणाच्च इत्यनेन पूर्वरूपे अस्ति विश्व उः अस् इत्यस्ति इदानीं ण्विप्रत्ययः पूर्वं कृतः खलु प्रत्ययलक्षणेन ण्विप्रत्ययं निमित्तीकृत्य अत्र पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणे सति विश्व ओः इदानीं वृद्धिरेचि इत्यनेन वृद्धौ विश्वौः विश्वौः अस् विश्वौहस् विश्वौहः इति रूपं सिद्ध्यत्येव एवं च ऊड्ग्रहणं विनापि सम्प्रसारणमात्रविधानेनैव तत्र विश्वौहः इति रूपस्य सिद्धौ ऊड्ग्रहणं व्यर्थम् ऊड्ग्रहणं व्यर्थीभूय इमां परिभाषां ज्ञापयति असिद्धं बहिरङ्गमन्तरङ्गे इति अन्तरङ्गे पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणे कर्तव्ये बहिरङ्गस्य बहिर्भूतशस्निमित्तकत्वेन सम्प्रसारणं बहिरङ्गं भवति अतः सम्प्रसारणस्य असिद्धत्वे सति तत्र गुणः कर्तुं न शक्यते गुणः न भवति चेत् तदानीं वृद्धिघटितं विश्वौहः इति रूपं न सिद्ध्यति ऊढ्विधाने तु तत्र गुणम् अन्तरा साक्षात् वृद्धिरेव प्रवर्तते अतः ऊड्ग्रहणम् एवं व्यर्थीभूय इमां परिभाषां ज्ञापयति अतः अस्याः परिभाषायाः ज्ञापकं वाहवोट् सूत्रस्थम् ऊड्ग्रहणम् इत्युक्तम् इयं परिभाषा वाहवोट् सूत्रस्थ ऊड्ग्रहणेन ज्ञापितत्वात् एषा परिभाषा सपादसप्ताध्यायीस्था इति शास्त्रे एवं सम्प्रदायः अस्ति येन सूत्रेण या परिभाषा ज्ञापिता तस्याः परिभाषायाः तत्सूत्रस्थत्वम् इति व्यवहारः अतः प्रकृते सपादसप्ताध्याय्यां विद्यमानेन वाहवोट् सूत्रेण ज्ञापितत्वात् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अपि सपादसप्ताध्यायीस्था इति निश्चीयते अतः एषा सपादसप्ताध्यायीस्था भवति अस्याः परिभाषायाः लिङ्गम् अन्तरङ्गशास्त्रत्वम् इति पूर्वमेव उक्तम् यदि अन्तरङ्गशास्त्रं त्रिपाद्याम् अस्ति चेत् तदानीं पूर्वत्रासिद्धमिति सूत्रम् एवं बोधयति सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रमसिद्धं स्यात् इति बोधयति तत्र यदि अन्तरङ्गशास्त्रं त्रिपाद्याम् अस्ति चेत् तदानीं सपादसप्ताध्यायीस्थायाः अस्याः परिभाषायाः दृष्ट्या त्रिपाद्याः असिद्धत्वात् त्रिपाद्यां विद्यमान अन्तरङ्गशास्त्रस्यैव अभावात् परिभाषायाः लिङ्गाभावात् इयं परिभाषा त्रिपाद्यां न प्रवर्तते इति निर्णयः स्वीकृतः अतः त्रिपाद्यां कदापि नाम त्रिपाद्यां यदि अन्तरङ्गशास्त्रम् अस्ति चेत् तदानीम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा तत्र न प्रवर्तते एव इति निर्णयः कृतः इदानीम् अत्र काचन शङ्का वर्तते विश्व ऊः अस् इत्यवस्थायां पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणः अन्तरङ्गः भवति इत्युक्तं परम् अस्य अन्तरङ्गत्वेपि नाजानन्तर्ये वैशिष्ट्यप्रक्लुप्तिः इति एका परिभाषा समनन्तरमेव आगमिष्यति सा परिभाषा किं बोधयति अजनिष्ठ अन्यानन्तर्यनिमित्तके अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गशास्त्रस्य बहिरङ्गत्वप्रयुक्ता सिद्धत्वं नास्ति इति बोधयति प्रकृते अत्र पुगन्तलघुपदस्य च इति सूत्रे सार्वधातुकार्धातुकयोः इति अनुवर्तते सार्वधातुकार्धधातुकं निमित्तीकृत्यैव लघुपदगुणः प्रवर्तते
तच्च निमित्तं कस्य विशेषणम् इति चेत् इकः विशेषणम् इत्याशयेन तत्र इकः विशेषणं भवति चेत् तदानीम् अजनिष्ठ अन्यानन्तर्यनिमित्तकं कार्यं भवति गुणः। अतः गुणे कर्तव्ये बहिरङ्गस्य सम्प्रसारणस्य असिद्धत्वं नास्ति। असिद्धत्वाभावे सति तत्र गुणः प्रवर्तते, तदनन्तरम् ऊठि सति विश्वौहः इति रूपं सिद्ध्यत्येव। सम्प्रसारणस्य असिद्धत्वं गुणस्य असिद्धत्वं नास्ति। गुणस्य असिद्धत्वाभावे सति तदानीम् ऊड्ग्रहणम् अन्तरापि तत्र विश्वौहः इति रूपं सिद्ध्यति। ऊड्ग्रहणं सुतरां नावश्यकं, ज्ञापनोत्तरमपि स्वांसे चारितार्थ्यं नास्ति इति। परन्तु तत्र इदानीं अत्र ग्रन्थे एव बहवः विचाराः सन्ति। ते च विचाराः तत्र तत्र पाठेषु लिखिताः सन्ति। इदानीम् अत्र निमित्तं इग्विशेषणं वा अङ्गविशेषणं वा इति विचारः अस्ति। यदि निमित्तं इग्विशेषणं भवति चेत् तदानीं किं भवति? सार्वधातुकार्धातुकाव्यवहितपूर्वस्य अङ्गावयवस्य इकः गुणः भवति इति। तथा चेत् इदानीं भिनत्ति इत्यादिस्थलेष्वपि इदानीं गुणस्य प्राप्तिः अस्ति। भिनत्ति इत्यत्र भिदधातुः रुदादिगणे अस्ति। तस्य लटि प्रथमपुरुषे एकवचने तिप्रत्यये रुदादित्वास्य निमिषति भिनद्ति इति स्थिते सार्वधातुकार्धातुकाव्यवहितपूर्वस्य पुगन्तलघूपदरूपस्य अङ्गस्य च अवयवः यः इक् इति चेत् अवयवः इक् तत्रापि अस्ति। अतः तत्र गुणः स्यात्। अतः तद्वारणार्थं किं कर्तव्यम्? अङ्गविशेषणं क्रियते। अङ्गविशेषणकरणेपि तत्र पुनः दोषः अस्त्येव। अतः तत्र इग्विशेषणं कृत्वा सार्वधातुकार्धातुकाव्यवहितपूर्वस्य इग्रूपस्य अङ्गावयवस्य उपधाभूतस्य गुणः इति कथनात् तत्र एकवर्णव्यवधाने इदानीं यदा भेत्ता इत्यादि स्थलेषु गुणः भवति इति निश्चीयते। वस्तुतः अङ्गे एव उत्थिताकाङ्क्षा भवति। अतः अङ्गावयवस्य निमित्तस्य प्रत्ययस्य अङ्गांशे एव उत्थिताकाङ्क्षा भवति। उत्थिताकाङ्क्षायाम् इदानीं किं भवति? अङ्गमेव तत्र अङ्गे एव तत्र निमित्तस्य अन्वयः वक्तव्यः। अतः इदानीं अजनिष्ठ अन्यानन्तरनिमित्तकत्वं नास्ति। अतः नाजानन्तरी एव शुचप्रक्लुप्तिः इति परिभाषायाः अत्र प्रवृत्तिः न भवति। अतः अत्र ज्ञापकत्वं स्वांसे चारितार्थ्यम् अस्त्येव इति प्रदर्शितम्। इदानीं पुनः ऊट्ग्रहणस्य प्रयोजनम् उच्यते। ऊट्ग्रहणं व्यर्थीभूय परिभाषां ज्ञापयति इति भवता उक्तं, परन्तु इदानीम् ऊट्ग्रहणस्य प्रयोजनम् अस्त्येव। वार्यूहः इति रूपसिद्धिः ऊट्ग्रहणस्य प्रयोजनं। प्रौहः इति रूपसिद्ध्यर्थम् ऊट्ग्रहणम् आवश्यकं। यदि अत्र एत्येतत् यदि ऊट् अस्ति चेत् प्रौहः इति भवति, ऊट् नास्ति चेत् प्रोहः इति रूपं भवति इति। तथा हि तत्र प्र इत्युपसर्गपूर्वक वहधातोः ण्विप्रत्ययः, स च ण्विप्रत्ययः सर्वलोपि प्रत्ययः। नित्वात् उपधावृद्धिः भवति। कृतन्तत्वेन प्रातिपदिकसंज्ञायां द्वितीया बहुवचने शस्प्रत्यये प्रवाह अस् इति स्थिते वाहः इति सूत्रमेव चेत् तदानीं सम्प्रसारणे पूर्वरूपे लघुपदगुणे सति प्र ओः अस् इति स्थिते वृद्धौ प्राप्तायां तां वृद्धिं बाधित्वा येङि पररूपम् इचनेन पररूपे सति प्रोहः इति रूपं भवति। ऊठि सति एत्येतत्यूट् इचनेन वृद्धौ प्रौहः इति रूपं भवति। अतः ऊट्ग्रहणस्य प्रयोजनमस्ति। कथं ज्ञापकत्वं युज्यते इति। एवमेव वार्यूहः इत्यत्रापि वारि वाहयति इत्यर्थे कर्मण्युपपदे ण्यन्तवाहधातोः ण्विप्रत्ययः विच् प्रत्ययः। विच् प्रत्यये वारिवाह
इत्यस्मात् कृदन्तत्वेन प्रातिपदिकसंज्ञायां द्वितीया बहुवचने शस् प्रत्यये वारी वारिवाह अस् इति स्थिते संप्रसारणे पूर्वरूपे लघुपदगुणे सति वारी ओस् अस् इति जाते यणि सति वार्योहः इति रूपं भवति। ऊट्पक्षे तु वार्यूहः इति रूपं भवति। एवं रीत्या अत्र ऊट् संप्रसारणयोः भेदसत्वात् तत्र ऊट् ग्रहणं व्यर्थम् इति कथं निश्चेतुं शक्यते इति चेत् तस्य समाधानम् उच्यते। भाष्यकारेण वाहवूट् सूत्रस्थं ऊट् ग्रहणं व्यर्थीभूय असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः ज्ञापकं भवति इत्युक्तम्। अतः भाष्यकारेण कथनात् अत्र एतादृशानां प्रयोगाणां उत्पत्तिः नास्ति इत्येव अभिप्रायः। तत्र ग्रन्थकारः एवं लिखति अकारान्तोपसर्गात् वहधातोः अकारान्त भिन्न उपपदात् ण्यन्त वाहि इत्यस्मात् च विप्रत्ययो वा विच्प्रत्ययो वा न भवतः एव अनभिधानात्। अतः एवं रीत्या वुड्ग्रहणस्य ज्ञापकत्वं वक्तुं शक्यते इति। तर्हि इदानीं लोके वार्यूहः प्रौहः इत्यादि प्रयोगाणि सन्ति खलु, तेषां प्रयोगाणां का गतिः इति चेत् तत्र न वहधातोः किन्तु ऊहधातुः अस्ति, ऊहवितर्के इति धातुः अस्ति। तर्हि तस्मात् इदानीं प्रौहः वार्यूहः इत्यादि रूपाणि भवन्ति इत्युच्यते। तर्हि इदानीम् अर्थः भिद्यते खलु, तत्र ऊहवितर्के इति धातुः, इदानीं वः प्रापणे इति धातुः, अर्थः भिद्यते खलु इति चेत् धातूनाम् अनेकार्थत्वात् तत्र अर्थभेदप्रयुक्तदोषः नास्ति इति। प्रौहः इति प्रयोगस्तु असाधुरेव, यतः ऊहधातोः क्विप्रत्ययोपि भवति। तदानीं क्विप्रत्यये सति ऊः इति हलन्तः शब्दः भवति। वहधातोः घै प्रत्यये सति ऊह इति अजन्तः शब्दः भवति। प्रादुहोडोढ्येष्येष्येषु इति वार्तिके वर्तमानः यः ऊह इति शब्दः अस्ति स च घयन्तः, ऊह इत्यनेन घयन्तस्य ग्रहणं कर्तव्यं। यदि क्विबन्तस्यापि द्वितीया बहुवचने ऊहः इति रूपं भवति, परन्तु अत्र विद्यमानः ऊहः प्रकृतिप्रत्यये मेलनेन जातः। ऊहु उहु वहु इत्यस्य ऊहु इति भवति, ऊहु अनन्तरं शस् उभयोः मेलनेन ऊह उह इति जातम्, ऊहः इति जातम्। अस्य ऊहस्य आनर्थक्यात् अत्र अर्थवद्ग्रहणेन अनर्थकस्य इति परिभाषा प्रवर्तते। अतः प्रौहः इति प्रयोगः न भवत्येव अस्य ऊहस्य आनर्थक्यात्।